सदृशां केयूरहारोज्ज्वलम् बिम्बोष्टिं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृताम् विष्णु ब्रह्मा सुरेन्द्रसेवितपदा तत्त्वस्वरूपां शिवाम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यं वारां निधम् मुक्ताहारलसत्किरीटी रुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नुपुरकिङ्किणीमणिधारां पद्मप्रभा भासुराम् सर्वाभीष्टफलप्रदां गिरिसुतां वाणी रमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीवैद्या शिववां भागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्रान्दिक्तबिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छण्मुख विघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधम् श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनर्चितापदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधाण्डपरां मीनाक्षी प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् नानायोगी मुनीन्द्र वृन्निवंसतिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्री युगलां नारायणेनार्चितां नादब्रह्मामयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् उद्यब्धानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलम् बिम्बोष्टिं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृताम् विष्णु ब्रह्मा सुरेन्द्रसेवितपदा तत्त्वस्वरूपां शिवाम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यं वारां निधम् मुक्ताहारलसत्किरीटी रुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नुपुरकिङ्किणीमणिधारां पद्मप्रभा भासुराम् सर्वाभीष्टफलप्रदां गिरिसुतां वाणी रमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीवैद्या शिववां भागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्रान्दिक्तबिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छण्मुख विघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्य
सन्ततमहं कारुण्यवारां निधिम् नानायोगी मुनीन्द्र ऋन्निवंसतिम् नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्री युगलां नारायणेनार्चितां नादब्रह्मामयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् उद्यब्धानु सहस्रकोटिसदृशां केयूरहारोज्ज्वलम् बिम्बोष्टिं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृताम् विष्णुब्रह्मासुरेन्द्रसेवितपदा तत्त्वस्वरूपां शिवाम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यं वारां निधम् मुक्ताहारलसत्किरीटी रुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नुपुरकिङ्किणीमणिधारां पद्मप्रभा भासुराम् सर्वाभीष्टफलप्रदां गिरिसुतां वाणी रमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीवैद्या शिववां भागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्रान्दिक्तबिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छण्मुखविघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधम् श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनर्चितापदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधाण्डबरां मीनाक्षी प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् नानायोगी मुनीन्द्र ऋन्निवंसतिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्री युगलां नारायणेनार्चितां नादब्रह्मामयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् उद्यब्धानु सहस्रकोटिसदृशां केयूरहारोज्ज्वलम् बिम्बोष्टिं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृताम् विष्णुब्रह्मासुरेन्द्रसेवितपदा तत्त्वस्वरूपां शिवाम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यं वारां निधम् मुक्ताहारलसत्किरीटी रुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नुपुरकिङ्किणीमणिधारां पद्मप्रभा भासुरां
भासुराम् सर्वाभीष्टफलप्रदां गिरिसुतां वाणी रमासेविताम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीवैद्या शिववां भागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्रान्वितबिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छण्मुख विघ्नराजजननीं श्रीमज्जगन्मोहिनीम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधम् श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनर्चितापदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधाण्डपरां मीनाक्षी प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् नानायोगी मुनीन्द्र ऋन्निवंसतिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्री युगलां नारायणेनार्चितां नादब्रह्मामयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् उद्यब्धानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलम् बिम्बोष्टिं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृताम् विष्णुब्रह्मासुरेन्द्रसेवितपदा तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यं वारां निधम् मुक्ताहारलसत्किरीटी रुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नुपुरकिङ्किणीमणिधारां पद्मप्रभा भासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणी रमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीवैद्या शिववां भागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्रान्वितबिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छण्मुख विघ्नराजजननीं श्रीमज्जगन्मोहिनीम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधम् श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनर्चितापदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधाण्डपरां मीनाक्षी प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् नानायोगी मुनीन्द्र ऋन्निवंसतिं
पुष्पविराजिताङ्घ्रीं युगलां नारायणेनार्चितां नादब्रह्मामयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम्। उद्यब्धानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलम् बिम्बोष्टिं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृताम् विष्णुब्रह्मासुरेन्द्रसेवितपदा तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यं वारानिधिम्। मुक्ताहारलसत्किरीटि रुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नुपुरकिङ्किणीमणिधारां पद्मप्रभा भासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणी रमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम्। श्रीवैद्या शिववां भागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्रान्दिक्तबिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छण्मुख विघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम्। श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनर्चितापदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधाण्डभरां मीनाक्षी प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम्। नानायोगी मुनीन्द्र ऋन्निवंसतिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्रीं युगलां नारायणेनार्चितां नादब्रह्मामयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम्। उद्यब्धानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलम् बिम्बोष्टिं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृतां विष्णुब्रह्मासुरेन्द्रसेवितपदा तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यं वारानिधिम्। मुक्ताहारलसत्किरीटि रुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नुपुरकिङ्किणीमणिधारां पद्मप्रभा भासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणी रमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम्।
बिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छण्मुख विघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधम् श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनर्चितापदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधाण्डबरां मीनाक्षी प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् नानायोगी मुनीन्द्र ऋन्निवंसतिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्रि युगलां नारायणेनार्चितां नादब्रह्मामयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् उद्यब्धानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलम् बिम्बोष्टिं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृताम् विष्णुब्रह्मासुरेन्द्रसेवितपदा तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यं वारां निधम् मुक्ताहारलसत्किरीटि रुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नुपुरकिङ्किणीमणिधारां पद्मप्रभा भासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणी रमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीवैद्या शिववां भागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्रान्दिक्तबिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छण्मुख विघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधम् श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनर्चितापदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधाण्डबरां मीनाक्षी प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् नानायोगी मुनीन्द्र ऋन्निवंसतिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्रि युगलां नारायणेनार्चितां नादब्रह्मामयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम्
उद्यब्धानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलम् बिम्बोष्टिं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृताम् विष्णुब्रह्मासुरेन्द्रसेवितपदा तत्त्वस्वरूपां शिवाम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यं वारां निधम् मुक्ताहारलसत्किरीटी रुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नुपुरकिङ्किणीमणिधारां पद्मप्रभा भासुराम् सर्वाभीष्टफलप्रदां गिरिसुतां वाणी रमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीवैद्या शिववां भागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्रान्दिक्तबिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छण्मुख विघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधम् श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनर्चितापदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधाण्डपरां मीनाक्षी प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् नानायोगी मुनीन्द्र ऋन्निवंसतिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्री युगलां नारायणेनार्चितां नादब्रह्मामयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् उद्यब्धानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलम् बिम्बोष्टिं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृताम् विष्णुब्रह्मासुरेन्द्रसेवितपदा तत्त्वस्वरूपां शिवाम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यं वारां निधम् मुक्ताहारलसत्किरीटी रुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नुपुरकिङ्किणीमणिधारां पद्मप्रभा भासुराम् सर्वाभीष्टफलप्रदां गिरिसुतां वाणी रमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीवैद्या शिववां भागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्रान्दिक्तबिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छण्मुख विघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं
श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनर्चितापदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधाण्डपरां मीनाक्षी प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिं नानायोगी मुनीन्द्र ऋन्निवंसतिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्रि युगलां नारायणेनार्चितां नादब्रह्मामयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् उद्यब्धानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलम् बिम्बोष्टिं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृताम् विष्णुब्रह्मासुरेन्द्रसेवितपदा तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यं वारां निधम् मुक्ताहारलसत्किरीटी रुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नुपुरकिङ्किणीमणिधारां पद्मप्रभा भासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणी रमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीवैद्या शिववां भागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्रान्दिक्तबिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छण्मुख विघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधम् श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनर्चितापदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधाण्डपरां मीनाक्षी प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् नानायोगी मुनीन्द्र ऋन्निवंसतिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्रि युगलां नारायणेनार्चितां नादब्रह्मामयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् उद्यब्धानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलम् बिम्बोष्टिं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृतां विष्णुब्रह्मासुरेन्द्रसेवितपदा तत्त्व
तत्त्वस्वरूपां शिवाम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यं वारां निधम् मुक्ताहारलसत्किरीटी रुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नुपुरकिङ्किणीमणिधारां पद्मप्रभा भासुराम् सर्वाभीष्टफलप्रदां गिरिसुतां वाणी रमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीवैद्या शिववां भागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्रान्दिक्तबिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छण्मुख विघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधम् श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनर्चितापदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधाण्डबरां मीनाक्षी प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् नानायोगी मुनीन्द्र ऋन्निवंसतिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्री युगलां नारायणेनार्चितां नादब्रह्मामयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् उद्यब्धानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलम् बिम्बोष्टिं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृताम् विष्णुब्रह्मासुरेन्द्रसेवितपदा तत्त्वस्वरूपां शिवाम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यं वारां निधम् मुक्ताहारलसत्किरीटी रुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नुपुरकिङ्किणीमणिधारां पद्मप्रभा भासुराम् सर्वाभीष्टफलप्रदां गिरिसुतां वाणी रमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीवैद्या शिववां भागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्रान्दिक्तबिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छण्मुख विघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधम् श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनर्चितापदां नारायणस्यानुजां
सन्ततमहं कारुण्यवारां निधिम् नानायोगी मुनीन्द्र ऋन्निवंसतिम् नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्री युगलां नारायणेनार्चितां नादब्रह्मामयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् उद्यब्धानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलम् बिम्बोष्टिं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृताम् विष्णुब्रह्मासुरेन्द्रसेवितपदा तत्त्वस्वरूपां शिवाम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यं वारां निधम् मुक्ताहारलसत्किरीटी रुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नुपुरकिङ्किणीमणिधारां पद्मप्रभा भासुराम् सर्वाभीष्टफलप्रदां गिरिसुतां वाणी रमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीवैद्या शिववां भागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्रान्दिक्तबिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छण्मुखविघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधम् श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनर्चितापदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधाण्डभरां मीनाक्षी प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् नानायोगी मुनीन्द्र ऋन्निवंसतिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्री युगलां नारायणेनार्चितां नादब्रह्मामयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् उद्यब्धानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलम् बिम्बोष्टिं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृताम् विष्णुब्रह्मासुरेन्द्रसेवितपदा तत्त्वस्वरूपां शिवाम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यं वारां निधम् मुक्ताहारलसत्किरीटी रुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नुपुरकिङ्किणीमणिधारां पद्मप्रभा भासुरां
भासुराम् सर्वाभीष्टफलप्रदां गिरिसुतां वाणी रमासेविताम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीवैद्या शिववां भागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्रान्दिक्तबिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छण्मुख विघ्नराजजननीं श्रीमज्जगन्मोहिनीम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधम् श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनर्चितापदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधाण्डपरां मीनाक्षी प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् नानायोगी मुनीन्द्र ऋन्निवंसतिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्रि युगलां नारायणेनार्चितां नादब्रह्मामयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् उद्यब्धानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलम् बिम्बोष्टिं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृताम् विष्णुब्रह्मासुरेन्द्रसेवितपदा तत्त्वस्वरूपां शिवाम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यं वारां निधम् मुक्ताहारलसत्किरीटी रुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नुपुरकिङ्किणीमणिधारां पद्मप्रभा भासुराम् सर्वाभीष्टफलप्रदां गिरिसुतां वाणी रमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीवैद्या शिववां भागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्रान्दिक्तबिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छण्मुख विघ्नराजजननीं श्रीमज्जगन्मोहिनीम् मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधम् श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनर्चितापदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधाण्डपरां मीनाक्षी प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् नानायोगी मुनीन्द्र ऋन्निवंसतिं
सिद्धिप्रदां नानापुष्पविराजिताङ्घ्रीं युगलां नारायणेनार्चितां नादब्रह्मामयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम्। उद्यब्धानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलम् बिम्बोष्टिं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृताम् विष्णुब्रह्मासुरेन्द्रसेवितपदा तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यं वारां निधम्। मुक्ताहारलसत्किरीटी रुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नुपुरकिङ्किणीमणिधारां पद्मप्रभा भासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणी रमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम्। श्रीवैद्या शिववां भागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्रान्वितबिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छण्मुख विघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधम्। श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनर्चितापदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधाण्डपरां मीनाक्षी प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम्। नानायोगी मुनीन्द्र ऋन्निवंसतिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्रीं युगलां नारायणेनार्चितां नादब्रह्मामयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम्। उद्यब्धानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलम् बिम्बोष्टिं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृतां विष्णुब्रह्मासुरेन्द्रसेवितपदा तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यं वारां निधम्। मुक्ताहारलसत्किरीटी रुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नुपुरकिङ्किणीमणिधारां पद्मप्रभा भासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणी रमासेवितां मीनाक्षीं प्रणतोऽस्मि
सन्ततमहं कारुण्यवारां निधिम् श्रीवैद्या शिववां भागनिलयां ह्रींकारमन्त्रोज्ज्वलां श्रीचक्रान्दिक्तबिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छण्मुख विघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधम् श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनर्चितापदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधाण्डपरां मीनाक्षी प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् नानायोगी मुनीन्द्र ऋन्निवंसतिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्री युगलां नारायणेनार्चितां नादब्रह्मामयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् उद्यब्धानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलम् बिम्बोष्टिं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृताम् विष्णुब्रह्मासुरेन्द्रसेवितपदा तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यं वारां निधम् मुक्ताहारलसत्किरीटि रुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जन्नुपुरकिङ्किणीमणिधारां पद्मप्रभा भासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणी रमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीवैद्या शिववां भागनिलयां ह्रींकारमन्त्रोज्ज्वलां श्रीचक्रान्दिक्तबिन्दुमध्यवसतिं श्रीमत्सभानायकीं श्रीमच्छण्मुख विघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततम्